इदानीं षष्ठः श्लोकः विचारणीयः। तस्य सम्बन्धः ननु ब्रह्मणो जगदुपादानत्वात् उपादानोपादेययोश्च अभेदात् विचित्रजगदभिन्नत्वेन ब्रह्मणः दुःखरूपत्वात् न तदभिन्नत्वेन जीवस्य परमपुरुषार्थप्राप्तिः इत्याशङ्क्य। इदानीं षष्ठश्लोकस्य सम्बन्धत्वेन पूर्वपक्षः कश्चन उपस्थाप्यते। ब्रह्मणः जगदुपादानत्वात्, ब्रह्म जगतः उपादानकारणम् इति वेदान्तेषु प्रसिद्धम्। यतो वा इमानि भूतानि जायन्ते इत्यादिभ्यः श्रुतिभ्यः ब्रह्मणः जगदुपादानत्वं ज्ञायते। तस्मात् उपादान उपादेययोश्च अभेदात्, उपादानोपादेययोः कार्यकारणयोः अभेदः अपि प्रसिद्धः। कार्यं कारणादभिन्नम् इत्येतद्लोके प्रसिद्धम्। यथा घटः मृदो न भिन्नः इति। तस्मात् विचित्रजगदभिन्नत्वेन ब्रह्मणः दुःखरूपत्वात् जगत् दुःखरूपम् इत्येतदपि प्रसिद्धम्। सर्वं जगत् दुःखरूपम् इति विवेकिनां प्रसिद्धं वर्तते। यद्यपि अविवेकिनः एतन्नावगच्छेयुः, तथापि विवेकिनां तु सर्वं जगद्दुःखमेव इत्येतद् योगसूत्रेऽपि प्रसिद्धं। दुःखमेव सर्वं विवेकिनाम् इति। जगतः दुःखरूपत्वात् ब्रह्मणः जगतश्च अभेदात् ब्रह्मणः अपि दुःखरूपत्वं प्राप्यते। जगदभिन्नत्वेन ब्रह्मणः दुःखरूपत्वात् जगदभिन्नत्वात् ब्रह्म अपि दुःखरूपम्। तस्मात् यदि जीवब्रह्मणोः ऐक्यम् इत्युच्यते तर्हि जीवस्य अपि दुःखरूपता एव स्यात्। न तदभिन्नत्वेन जीवस्य वेदान्ते यज्जीवब्रह्मयोः ऐक्यमुच्यते ततः जीवस्य जगदभिन्नत्वेन परमपुरुषार्थप्राप्तिर्न स्यात्। परमपुरुषार्थप्राप्तिः न स्यात्। यदि जीवः ब्रह्माभिन्नः तर्हि ब्रह्माभिन्नत्वेन जीवस्य परमपुरुषार्थप्राप्तिर्न स्यात्। ब्रह्माभिन्नत्वप्राप्त्या वा ब्रह्माभिन्नत्व अवगत्या वा जीवस्य परमपुरुषार्थप्राप्तिर्न स्यात्।
कुतः ब्रह्मणः दुःखरूपत्वात् तदभिन्नस्य जीवस्यापि दुःखरूपत्वम् एव स्यादित्यतः इत्याशङ्क्या इति आशङ्का। अस्य समाधानं सिद्धान्तिना अभिधीयते। ब्रह्मणः स्वप्रकाशपरमानन्दरूपत्वात् सिद्धान्ती ब्रूते एवं न ब्रह्मणः दुःखरूपत्वम् इत्येतन्न सम्यक्। कुतः वेदान्तेषु ब्रह्मणः परमानन्दरूपत्वम् एव श्रूयते। सत्यं ज्ञानमनन्तं ब्रह्म रसो वै सः एष ह्येवानन्दयाति भूमा एव सुखम् इत्याद्याः श्रुतयः ब्रह्मणः परमानन्दरूपत्वं ब्रुवते। तस्मात् ब्रह्मणः दुःखरूपत्वम् इति यत्पूर्वपक्षिणा अभिहितं तन्न समीचीनम्। ब्रह्मणः स्वप्रकाशपरमानन्दरूपत्वात् ब्रह्म स्वप्रकाशपरमानन्दरूपम् न तु जगद्वत् जडं वा दुःखरूपं वा ब्रह्म, किन्तु जगद्विलक्षणत्वेन स्वप्रकाशं परमानन्दत्वं स्वप्रकाशत्वं परमानन्दत्वं च ब्रह्मणो रूपं ब्रह्मणः स्वरूपम्। तस्मात् ब्रह्मणि ब्रह्मणः स्वरूपे दुःखत्वापादनं नोपपद्यते। एवं चेत् कार्यभूतस्य जगतः सम्बन्धात् कारणभूते ब्रह्मणि दुःखरूपत्वं वक्तुं शक्यते किम् इति चेत् तदपि न भवति। कुतः यद् ब्रह्मणः जगत्कारणत्वम् उच्यते तत् मृद्वत् कारणत्वं न भवति, मृदादिवत् ब्रह्मणः कारणत्वं न भवति। यदा मृद्घटस्य कारणम् इत्युच्यते तदा मृत् घटस्य परिणाम्युपादानं भवति, किन्तु ब्रह्म जगतः परिणाम्युपादानकारणं न भवति, किन्तु विवर्तोपादानकारणम् इत्येव वेदान्तराद्धान्तः। विवर्तोपादानकारणम् इत्युक्ते ब्रह्मणः अधिष्ठानत्वमात्रम् इत्यभिप्रायः। यथा मृद्घटाकारेण परिणमते तथा ब्रह्म जगदाकारेण न परिणमते, किन्तु मिथ्याभूतस्य अविद्याकल्पितस्य जगतः अधिष्ठानत्वम् एव ब्रह्मणः कारणत्वम्। तदेव विवर्तकारणत्वं विवर्तोपादानकारणत्वम् इत्युच्यते। तदेव अत्रोच्यते निखिल जगद् भ्रम अधिष्ठानत्वेन कारणत्वव्यपदेशात्। ब्रह्मणः यत् यः कारणत्वव्यपदेशः स न परिणामि कारणत्वाभिप्रायेण, किन्तु निखिल जगद् भ्रम अधिष्ठानत्वेन, जगत् इति कश्चन भ्रमः नाम अध्यासः, तस्य अध्यासस्य अधिष्ठानत्वम् एव ब्रह्मणः कारणत्वम्। अधिष्ठानत्वेन कारणत्वव्यपदेशात्
अध्यस्तेन च समं संबंधाभावात् अध्यस्तेन जगता सह ब्रह्मणः वास्तवः पारमार्थिकः कोऽपि संबंधो नास्ति। यथा रज्जुसर्पयोः संबंधोऽपि अध्यस्तः एव। रज्जौ अध्यस्तः यः सर्पो वर्तते तेन सह रज्ज्वाः संबंधः कीदृशः वास्तवः संबंधो वर्तते वा इति चेत् वास्तवः संबंधः नास्ति। संबंधोऽपि कल्पितः एव, मिथ्या एव। तथैव कल्पितेन जगता सह ब्रह्मणः संबंधोऽपि कल्पितः एव। तस्मात् ब्रह्मणः जगता सह कोऽपि पारमार्थिकः संबंधो नास्ति इत्यतः जगति यद्दुःखात्मकत्वं वर्तते तेन सह ब्रह्मणः कोऽपि संबंधो नास्ति। न तत्र अनर्थलेशोऽप्यस्ति इत्याह। तत्र नाम ब्रह्मणि अनर्थलेशोऽपि नास्ति। अनर्थस्य ईषदप्याशंका नास्ति। तस्मात् यज्जगदभिन्नत्वेन ब्रह्मणः दुःखात्मकत्वं तदभिन्नत्वेन जीवस्य दुःखात्मकत्वं च पूर्वपक्षिणा आशंकितं तन्न साधु इत्येतत् श्लोकेन उच्यते, श्लोकेन प्रतिपाद्यते। श्लोकं पठामः। षष्ठः श्लोकः। न शुक्लं न कृष्णं न रक्तं न पीतं न कुब्जं न पीनं न ह्रस्वं न दीर्घम् अरूपं तथा ज्योतिराकारकत्वात् तदेको वशिष्ठः शिवः केवलोऽहम्। न शुक्लं न कृष्णं न रक्तं न पीतम् इति सर्वेपि वर्णाः प्रतिषिध्यन्ते। शुक्लत्वादयो वर्णाः ब्रह्मणि न सन्ति इति वर्णस्य वर्णानां ब्रह्मणि प्रतिषेधः। न कुब्जं न पीनं। कुब्जम् इत्युक्ते अणुः इत्यभिप्रायः। अणु इत्यभिप्रायः। ब्रह्मणि अणुपरिमाणं परिमाणवत्वं न भवति। न पीनं। पीनम् इत्युक्ते महत्परिमाणवत्वं पीनत्वम् इत्युच्यते। पीनत्वं ब्रह्मणि नास्ति। नाम ब्रह्मणः महत्परिमाणम् अपि नास्ति। न ह्रस्वं। ह्रस्वम् इति परिमाणविशेषः ह्रस्वत्वम् इति। न दीर्घं। दीर्घत्वं दैर्घ्यम् अपि ब्रह्मणि नास्ति। इत्युक्ते नैयायिकाः द्रव्येषु
एते चत्वारः परिमाणाः वर्तन्ते इति नैयायिकाः मन्यन्ते। एतेषां चतुर्णामपि परिमाणानां ब्रह्मणि निषेधः अनेन पादेन कृतः। अरूपम् अरूपम् इत्युक्ते अप्रमेयम् इत्यभिप्रायः। ब्रह्म विषयो न भवति, दृश्यं न भवति इत्यभिप्रायः। तथा ज्योतिराकारकत्वात् अरूपत्वे हेतुरुच्यते ज्योतिराकारकत्वादिति। नाम स्वयं प्रकाशरूपत्वात् स्वयं ज्योतिरूपत्वात् ब्रह्म अप्रमेयम्। तस्मात् ब्रह्मणि रूपादयो वा परिमाणादयो वा न सन्ति इत्यभिप्रायः। तदेकोऽवशिष्टः शिवः केवलोऽहम् इति तु पूर्वमेव उक्तम्, व्याख्यातम्। इदानीं व्याख्यानं पश्यामः। कुब्जम् अणुः पीनं महत्। कुब्जम् इत्युक्ते अणु, पीनं नाम महत् इत्यर्थः। तेन अणु महत् ह्रस्वं दीर्घम् इति चतुर्विध परिमाण निषेधात् नैयायिकैः द्रव्याणां चतुर्विध परिणाम विशेषाः प्रकीर्त्यन्ते। अणु परमाणूनां परिमाणम् अणुपरिमाणम् इत्युच्यते। केषाञ्चित् परिमाणः महत्परिमाणः इत्युच्यते। यथा शरीरस्य परिमाणं किम् इति चेत् महत्परिमाणं शरीरम् इत्युच्यते। नाम महत् इत्युक्ते वेदान्तिनां यत् महत्त्वम् उच्यते। वेदान्तिभिः महत् शब्देन किम् अवगम्यते इत्युक्ते अनन्तत्वम् अवगम्यते। ब्रह्म महत् इत्यस्माभिरपि क्वचिदुच्यते। तत्र महत् शब्देन आनन्त्यं गम्यते। किन्तु नैयायिकानां मते महत्त्वम् इत्युक्ते आनन्त्यं न। यद्यत् अणुपरिमाणं न भवति, अणुपरिमाणापेक्षया अधिकपरिमाणं भवति, तत् महत्परिमाणम् इत्युच्यते। तादृशं महत्परिमाणवत्वं ब्रह्मणः अस्माभिर्नाङ्गीक्रियते। तस्मादेव महत्त्वम् अपि निषिध्यते। द्रव्यस्य परिमाणभूतं यद् महत्त्वं नैयायिकैः स्वीक्रियते तत् अस्माभिर्निषिध्यते। पीनं नाम महत्। तेन अणु महत् ह्रस्वं दीर्घम् इति चतुर्विध परिमाण निषेधात् चतुर्विध परिमाण विशेषाः निषिध्यन्ते। चतुर्विध परिमाण निषेधः चतुर्णां वर्णानाम् अपि निषेधः।
पूर्वं कृतः न शुक्लम् इत्यादि एतैः निषेधैः ब्रह्मणि गुणाः न सन्ति इत्येतदुक्तं भवति। नैयायिकैः 24 गुणाः अभिधीयन्ते, ते 24 गुणाः ब्रह्मणि न सन्ति। यदि गुणाः न सन्ति तर्हि ब्रह्म नैयायिक सम्मतं द्रव्यं न भवितुमर्हति। नैयायिकैः 9 द्रव्याणि स्वीक्रियन्ते। नवद्रव्याणि सन्ति इति नैयायिकाः वा वैशेषिकाः वा वदन्ति। तेषां मते आत्मा अपि द्रव्यविशेषः एव। आत्मा इति द्रव्यविशेषः, जीवात्मा परमात्मा इति द्रव्यविशेषौ। तेषां मते द्रव्यम् इत्युक्ते गुणस्य आश्रयः द्रव्यम् इत्युच्यते। यत्र गुणाः समवायसम्बन्धेन तिष्ठन्ति तत् द्रव्यम् इति नैयायिकानां मतम्। यदि ब्रह्मणि गुणाः न सन्ति तर्हि ब्रह्म द्रव्यं न भवितुमर्हति। नैयायिकानां वैशेषिकाणां वा पदार्थविशेषेषु अन्यतमः यः पदार्थो वर्तते द्रव्यम् इति, तद्द्रव्यं ब्रह्म न इत्यभिप्रायः। तदेव उक्तमिदानीं चतुर्विधपरिमाणनिषेधात् द्रव्यत्वप्रतिषेधः, ब्रह्मणः द्रव्यत्वप्रतिषेधः। ब्रह्म नैयायिकोक्तं द्रव्यं न भवति। तत्र हेतुः रूप्यते इति रूपं, तत्र हेतुः अरूपम् इति। द्रव्यं कुतो न भवति इत्यत्र हेतुः अरूपम् इति। रूप्यते इति रूपम्, अत्र रूपम् इत्यस्य अर्थः रूप्यते इति रूपम्। यत् रूप्यते, ज्ञायते तत् रूपम्। रूप्यते प्रमीयते इति रूपम्। प्रमेयम् इत्यर्थः। प्रमेयम् इत्युक्ते प्रमायाः विषयः इत्यभिप्रायः। प्रमायाः विषयः, ज्ञानस्य विषयः इति रूपम् इत्यस्य अर्थः। अरूपम् इत्युक्ते न रूपम् अरूपम्, अप्रमेयम् इत्यभिप्रायः। अप्रमेयरूपम्, ब्रह्मणः स्वरूपम् अप्रमेयम्। अप्रमेयत्वे को हेतुः? तस्मात् पूर्वमुच्यते तेन सर्वेषामेव द्रव्यगुणकर्मादिपदार्थानां तत्तद्वाद्यभ्युपगतानां निषेधः। अप्रमेयम् इत्युक्ते द्रव्यस्य निषेधः, द्रव्यत्वस्य निषेधः कृत एव भवति। अपि च अनेकवाद्यभ्युपगतानाम् अन्येषां पदार्थानाम् अपि
निषेधः सम्पादितो भवति। तेन सर्वेषाम् एव नाम द्रव्यगुणकर्मादि पदार्थानां द्रव्यगुणकर्मादयः ये ये पदार्थाः तत्तद्वादिभिः अभ्युपगम्यते। यथा नैयायिकैः षोडश पदार्थाः अङ्गीक्रियन्ते, वैशेषिकैः सप्त पदार्थाः स्वीक्रियन्ते इति नैयायिकस्य वैशेषिकस्य च एवं भेदो वर्तते। पदार्थानां संख्यायां तेषां भेदो वर्तते, वैमत्यं वर्तते। अपि च सांख्यैः 25 तत्त्वानि स्वीक्रियन्ते। आत्मा एतेषु तत्त्वेषु अन्तर्भूतं वा 25 तत्त्वेषु आत्मा अन्यतमो वा ब्रह्म अन्यतमं वा इति चेत् न। तत्तद्वाद्यभ्युपगतानां पदार्थानां निषेधः। तथा च श्रुतयः, तत्र श्रुतयः अपि प्रमाणानि सन्ति। अस्थूलम्, अनणु, अह्रस्वम्, अदीर्घम्, अलोहितम् इत्याद्या, अशब्दम्, अस्पर्शम्, अरूपम्, अव्ययम्, तथा रसं नित्यमगन्धवच्च यत् इत्याद्याश्च सर्वानर्थशून्यं परमात्मस्वरूपं प्रतिपादयन्ति। एताः श्रुतयः सर्वानर्थशून्यं नाम प्रपञ्चविलक्षणं, नैयायिकोक्ताः तत्तद्वाद्यभ्युपगताः सर्वेऽपि पदार्थाः प्रपञ्चे एव अन्तर्भूताः सन्ति, किन्तु ब्रह्म एतेषु कोऽपि पदार्थो न भवति इत्यतः जगद्विलक्षणं ब्रह्म इत्येतत् सिद्ध्यति। तस्मात् सर्वानर्थशून्यं ब्रह्म परमात्मस्वरूपं सर्वानर्थशून्यं प्रतिपादयन्ति। एताः श्रुतयः प्रतिपादयन्ति। श्रौतस्याप्यर्थस्य न्यायेन निर्णयाय हेतुमाः। यदिदानीम् उक्तः, इदानीं प्रतिपादितः यो अर्थः सः श्रौतः नाम श्रुत्या प्रतिपादितः एव अर्थः। श्रौतस्यापि अर्थस्य यद्यप्ययम् अर्थः श्रौतः नाम अत्र श्रुतिरेव प्रमाणम्, तथापि तस्य अर्थस्य न्यायेन निर्णयः कर्तव्यः। न्यायेन अयमर्थः संभावनीयः इत्यतः तत्र हेतुमाः। को हेतुः? ज्योतिराकारकत्वादिति। ज्योतिराकारकत्वादिति हेतुः। ज्योतिराकारकत्वादित्ययं शब्दः इत्येतत् पदं व्याख्यायते। स्वप्रकाशज्ञानरूपत्वेन अप्रमेयत्वात्। स्वप्रकाशज्ञानरूपत्वेन स्वप्रकाशचैतन्यरूपत्वेन अप्रमेयत्वात् ब्रह्मणः अप्रमेयत्वात्। प्रमेयत्वे घटादिवत् जडत्वापत्तेः। ब्रह्म अप्रमेयम् इत्यत्र का युक्तिः इति चेत् प्रमेयत्वे घटादिवत् जडत्वापत्तेः
यदि ब्रह्म प्रमेयं तर्हि घटादिवत् ब्रह्मणः अपि जडत्वं स्यात्, किन्तु ब्रह्म स्वप्रकाशरूपं चैतन्यरूपं तस्मात् ब्रह्मणः अप्रमेयत्वं सिद्धं भवति। एतद् ब्रह्मणः अप्रमेयत्वे हेतु। ब्रह्म अप्रमेयं तत्र हेतुः ज्योतिस्वरूपत्वात् चैतन्यस्वरूपत्वादिति। तत्र अन्वयः अन्वयव्याप्तिः कर्तुं न शक्यते, व्यतिरेकव्याप्तिरेव कर्तुं शक्यते। इदम् अनुमानं केवलव्यतिरेकि। अन्वयदृष्टान्तः वक्तुं न शक्यते। यत् प्रमेयं भवति तद् जडं भवति। यत्र प्रमेयत्वं तत्र जडत्वम्, अथवा यत्र जडत्वं तत्र प्रमेयत्वम् इत्यपि वक्तुं शक्यते। तत्र व्यतिरेकदृष्टान्तः घटादिवत् इति। प्रमेयत्वे घटादिवत् जडत्वापत्तेः इति व्यतिरेकदृष्टान्तः। भूयोऽपि आत्मनः अप्रमेयत्वे श्रुतिः प्रदर्श्यते। एतदप्रमयं ध्रुवम् इत्यादि श्रुतेरित्यर्थः। एतद् अप्रमयम् इति श्रुतिः। अप्रमयम् इत्युक्ते अप्रमेयम् इत्यर्थः। एतदप्रमयं ध्रुवम् इत्यादि श्रुतेः ब्रह्म अप्रमेयम् इत्येतत् सिद्ध्यति। एवम् इति षष्ठः श्लोकः। इदानीं सप्तमस्य श्लोकस्य सम्बन्धः विचारणीयः। ननु कस्य ब्रह्मभाव उपदिश्यते ब्रह्मणः अब्रह्मणो वा इति चोद्यम्। तत्त्वमस्यादिभिर्वाक्यैः जीवस्य ब्रह्मभावः उपदिश्यते, जीवस्य ब्रह्मत्वम् उपदिश्यते। इदं यद् ब्रह्मत्वम् उपदिश्यते तत् ब्रह्मणः अन्यस्य वा ब्रह्मणः एव वा इति प्रश्नः। ननु कस्य ब्रह्मभावः उपदिश्यते ब्रह्मणः वा अथवा अब्रह्मणः वा ब्रह्म भिन्नस्य वा इति विकल्पः। पूर्वपक्षी ब्रूते न अन्त्यः। अन्त्यः नाम अब्रह्मणः ब्रह्मत्वम् उपदेष्टुं न शक्यते। कुतः तस्य जडत्वादसत्वाच्च यत् ब्रह्म भिन्नं तज्जडम् अपि च तत् असत् नाम मिथ्या। जडस्य मिथ्याभूतस्य अब्रह्मणः ब्रह्मणा सह ऐक्यम् उपदेष्टुं न शक्यते। यदि श्रुतयः अब्रह्मणः ब्रह्मणा ऐक्यं प्रतिपादयन्ति तर्हि श्रुतयः अप्रामाणिकाः अप्रमाणं स्युः। श्रुतीनाम् अप्रामाण्यं स्यात्। तस्मात् न अन्त्यः।
अन्त्यः पक्षः नाम द्वितीयः पक्षः न स्वीकार्यः न प्रथमः प्रथमोऽपि पक्षः न साधु कुतः उपदेशानर्थक्यात् प्रथमे पक्षे उपदेशानर्थक्यम् आपाद्यते यदि कश्चन स्वयमेव ब्रह्म तर्हि त्वं ब्रह्म इति उपदेशस्य किमपि प्रयोजनं नास्ति। यथा कश्चन देवदत्तः अस्ति तं प्रति त्वं देवदत्तः इति कश्चन वदति चेत् तस्य किमपि प्रयोजनं नास्ति, स तु स्वयमेव देवदत्तः। उपदेशानर्थक्यात् कस्मादुपदेशानर्थक्यं ब्रह्मभावस्य स्वत एव सिद्धत्वात् तस्य ब्रह्मभावः स्वत एव सिद्धः इति ब्रह्मत्वस्य ब्रह्मत्वं न उपदेष्टव्यम् तस्मात् प्रथमोऽपि पक्षः न युज्यते। तस्मात् तत्त्वमसीति उपदेशानर्थक्यम् इति पूर्वपक्षः। इदानीं सिद्धान्ती ब्रूते जीवस्य स्वतो ब्रह्मभावे अपि अविद्याव्यवधानं ज्ञानेन निवर्त्यते इति चेत् जीवः यद्यपि स्वतः ब्रह्म यद्यपि वस्तुतः जीवो ब्रह्मादभिन्नः तथापि अविद्याव्यवधानं वर्तते, अविद्यारूपं व्यवधायकं वर्तते। जीवस्य ब्रह्मणः च मध्ये व्यवधानं किं वर्तते इति चेत् अविद्या एव तत्र व्यवधानम्। तस्य अविद्याव्यवधानस्य निवृत्तिरपेक्षते। सा निवृत्तिः ज्ञानेन सम्पाद्यते, ज्ञानेन निवर्त्यते, ज्ञानेन अविद्याव्यवधानं निवर्त्यते इति चेत् नाम अविद्यानिवृत्त्यर्थम् उपदेशः अपेक्षितः। तस्माद् उपदेशानर्थक्यम् इति यो दोषः पूर्वपक्षिणा आपादितः तादृशः दोषः नास्ति इति सिद्धान्तिनः अभिप्रायः। इदानीं पूर्वपक्षी ब्रूते न तथा न, अविद्यानिवृत्त्यर्थम् उपदेशः इति सिद्धान्तिना वक्तुं न शक्यते। कुतः? अविद्यानिवृत्तेः आत्मभिन्नत्वे द्वैतापत्तेः ब्रह्मणो असिद्धिप्रसंगात् तदुक्तं वार्तिके अव्यावृत्ताननुगतं वस्तु ब्रह्मेति भण्यते ब्रह्मार्थो दुर्लभोऽत्र स्यात् द्वितीये सति वस्तुनि इति। पूर्वपक्षी पृच्छति या अविद्यानिवृत्तिः सिद्धान्तिना उक्ता सा अविद्यानिवृत्तिः ब्रह्मणो भिन्ना वा अभिन्ना वा इति। आत्मनो भिन्ना वा अभिन्ना वा
इति विकल्पः। यदि प्रथमः पक्षः स्वीक्रियते तत्र दोषो वर्तते। अविद्यानिवृत्तेः आत्मभिन्नत्वे, अविद्यानिवृत्तिः आत्मनो भिन्ना इति यदि सिद्धान्तिना उच्यते तर्हि किं स्यात्? द्वैतापत्तेः। तर्हि ज्ञानादूर्ध्वं यद्यपि अविद्या नष्टा तथापि तत्र किं स्यात्? ब्रह्म भवेत्, ब्रह्मणः सह अविद्यानिवृत्तिः इति कश्चन पदार्थोऽपि भवेत्। ज्ञानादूर्ध्वम्। एवं चेत् तत्र द्वैतापत्तिः स्यात्। ज्ञानादूर्ध्वं ब्रह्म मात्रं न तिष्ठेत्। ज्ञानादूर्ध्वं ब्रह्म अस्ति, ब्रह्मणा सह अविद्यानिवृत्तिरप्यस्ति इति पदार्थद्वयस्य प्रसक्तिः स्यात्। यदि पदार्थद्वयं वर्तते तर्हि द्वैतापत्तिः स्यात्। अपि च यदि अविद्यानिवृत्तिः सत्या इत्युच्यते, ब्रह्म सत्यम् अविद्यानिवृत्तिरपि सत्या इत्युच्यते, तर्हि ब्रह्मणः द्वितीयं किञ्चित् सत्यं, ब्रह्मणः अन्यत् किञ्चित् सत्यं स्वीकृतं स्यात्। एवं चेत् ब्रह्मणः ब्रह्मत्वम् एव हीयेत। कुतः? ब्रह्म एकमेवाद्वितीयं सत्यं ज्ञानम् अनन्तम् इति ब्रह्मणः लक्षणम्। यदि तत्र द्वितीयं किञ्चित् वर्तते तर्हि ब्रह्मणः आनन्त्यं न स्यात्, तत्र वस्तुपरिच्छेदः स्यात्। एवं चेत् तत् ब्रह्म इत्येव वक्तुं न शक्यते। अविद्यानिवृत्तेः आत्मभिन्नत्वे द्वैतापत्तेः, द्वैतापत्तिः इति दोषः ब्रह्मणः असिद्धिप्रसंगात्। यदि द्वैतापत्तिः तर्हि ब्रह्मणः असिद्धिः स्यात्। नाम अद्वितीयं किञ्चित् वस्तु वर्तते इति वक्तुं न शक्येत। तदुक्तं वार्तिके। ब्रह्म किम् इत्येतद्वार्तिके एवमुक्तं वर्तते। अव्यावृत्ताननुगतं वस्तु ब्रह्मेति भण्यते। अव्यावृत्त अननुगतं वस्तु इत्युक्ते व्यावृत्त अव्यावृत्त धर्म शून्यम् इत्यभिप्रायः। ब्रह्मणि व्यावृत्तः कश्चित् धर्मो नास्ति, अव्यावृत्तोऽपि कश्चित् धर्मो नास्ति। नाम अनुगतः कश्चन धर्मः ब्रह्मणि नास्ति। अनुगतः धर्मः इत्युक्ते यो धर्मः ब्रह्मणि सर्वत्र वर्तते तादृशः कश्चन धर्मः ब्रह्मणि नास्ति। अननुगतः कश्चन धर्मः इत्युक्ते यः ब्रह्मणि सर्वत्र नास्ति किन्तु एकदेशे कश्चन धर्मः अस्ति, तादृशोऽपि धर्मः ब्रह्मणि नास्ति। नाम धर्मशून्यम् इत्यभिप्रायः।
ब्रह्मणि कोऽपि धर्मः नास्ति, गुणः नास्ति, तादृशं वस्तु ब्रह्म इति भण्यते, ब्रह्म इति उच्यते। यन्निर्धर्मकं वस्तु, निर्धर्मकम् एव अनन्तं भवति, निर्धर्मकम् अनन्तं वस्तु ब्रह्म। ब्रह्मार्थो दुर्लभोऽत्र स्यात् द्वितीये सति वस्तुनि। यदि द्वितीयं किंचित् वस्तु वर्तते, द्वितीये वस्तुनि सति यदि द्वितीयस्य कस्यचित् वस्तुनः सत्यत्वं स्वीक्रियते, तदा ब्रह्मार्थो दुर्लभोऽत्र स्यात्। अत्र नाम ब्रह्मणि ब्रह्मार्थः, ब्रह्मशब्दस्य यः अर्थः सः दुर्लभः स्यात्। नाम ब्रह्मणः यल्लक्षणं वेदान्तेष्वभिहितं तल्लक्षणं ब्रह्मणि न समन्वयं यायात्। इति एतत् अविद्यानिवृत्तिः इत्यस्य ब्रह्मणः भिन्नत्वे अयं दोषः। तस्मात् सिद्धान्तिना अविद्यानिवृत्तिर्ब्रह्मणो भिन्ना इति वक्तुं न शक्यते। इदानीं द्वितीयः पक्षः अविद्यानिवृत्तिः ब्रह्मणः अभिन्ना इति द्वितीयः पक्षः युज्यते वा इति चेत् सोऽपि पक्षो न युज्यते। अभिन्नत्वे च उपदेशानर्थक्यम् इत्युक्तम्। अभिन्नत्वे नाम अविद्यानिवृत्तेः ब्रह्मणः अभिन्नत्वे नाम अविद्यानिवृत्तिः ब्रह्मणः स्वरूपमेव इति यद्युच्यते तर्हि उपदेशानर्थक्यं स्यात्। उपदेशानर्थक्यं कुतः? ब्रह्मणः स्वरूपं तु सिद्धमेव वर्तते इति तस्य साध्यता नास्ति, उपदेशेन साधनीयं न भवति। तस्माद् उपदेशानर्थक्यम् इति उभयोरपि पक्षयोः दोषः अस्ति। तस्मात् अविद्यानिवृत्तिः उपदेशस्य फलम् इति सिद्धान्तिना वक्तुं न शक्यते। अत्र किं परमार्थतः? इदानीं सिद्धान्ती पूर्वपक्षिणं प्रति पृच्छति, अत्र किं परमार्थतः फलाभावम् अभिप्रैषि किं वा प्रतीतितोऽपि इति सिद्धान्ती पूर्वपक्षिणं पृच्छति। पूर्वपक्षिणा किमुक्तम्? उपदेशस्य किमपि फलं नास्ति इति। तत्त्वमसि इत्यादेः उपदेशस्य किमपि प्रयोजनं नास्ति इति पूर्वपक्षिणा अभिप्रेतम्। तत्प्रति सिद्धान्ती पृच्छति, भवता यत् फलाभावः, उपदेशस्य फलाभावः भवता उच्यते, सः किं परमार्थतः फलाभावः उत प्रतीतितोऽपि फलाभावः इति।
अत्र किं परमार्थतः फलाभावम् अभिप्रैषि नाम सत्यं किमपि फलं नास्ति इत्यभिप्रैषि इति भवतः अभिप्रायः इति तव अभिप्रायः उत प्रतीतितोऽपि फलाभावम् अभिप्रैषि प्रतीतितोऽपि नाम व्यावहारिकः अपि फलाभावः इति भवतः अभिप्रायः इति सिद्धान्ति पूर्वपक्षिणं प्रति विकल्पेन पृच्छति। तत्र आद्यम् इष्टापत्या परिहरति। तत्र यदि पूर्वपक्षिणः अभिप्रायः आद्यः नाम परमार्थतः फलाभावः परमार्थतः फलाभावः इति पूर्वपक्षिणः अभिप्रायः तर्हि तत् अस्माकम् इष्टमेव वयमपि तदेव स्वीकुर्मः परमार्थतः उपदेशस्य किमपि फलं नास्ति इत्येतत् अस्माकम् इष्टमेव। तस्मात् सा आपत्तिः परमार्थतः फलम् उपदेशस्य फलं नास्ति इति पूर्वपक्षिणः या आपत्तिर्वर्तते सा अस्माकम् इष्टा एव। इति सिद्धान्ती उत्तरं ब्रूते। इष्टापत्या परिहरति। प्रथमः विकल्पः प्रथमः पक्षः अस्मदिष्टः इति प्रथमस्य पक्षस्य परिहारः। सः परिहारः श्लोकद्वारा प्रतिपाद्यते। श्लोकं पठामः। न शास्ता न शास्त्रम् न शिष्यो न शिक्षा न च त्वन्न चाहम् न चायं प्रपञ्चः स्वरूपावबोधो विकल्पा सहिष्णुः तदेको वशिष्ठः शिवः केवलोऽहम्। भूयोऽपि पठामः। न शास्ता न शास्त्रं न शिष्यो न शिक्षा न च त्वन्न चाहं न चायं प्रपञ्चः स्वरूपावबोधो विकल्पा सहिष्णुः तदेको वशिष्ठः शिवः केवलोऽहम्। प्रथमे पक्षे इष्टापत्तिः श्लोकस्य प्रथमार्धेन प्रदर्श्यते। न शास्ता न शास्त्रं न शिष्यो न शिक्षा न च त्वन्न चाहं न चायं प्रपञ्चः। वस्तुगत्या परमार्थतः शास्ता नाम गुरुः उपदेष्टा शास्त्रं शिष्यः अपि च शिक्षा नाम उपदेशः
एतत् सर्वम् अपि परमार्थतः नास्त्येव। परमार्थतः अद्वैतमेव सत्यम्। तस्मात् तत्र शास्त्रादिभेदः परमार्थतो नास्ति। तस्मात् परमार्थतः उपदेशः एव नास्ति। यदि उपदेशः एव नास्ति तर्हि उपदेशः निष्फलः इत्ययं वादः, इत्ययं दोषः केनापि वक्तुं न शक्यते पारमार्थिकदृष्ट्या। न च त्वं न चाहं त्वम् अहं गुरुर्वदति, सिद्धान्ती ब्रूते, गुरुर्वा सिद्धान्ती वा ब्रूते, त्वं वा अहं वा अयं प्रपञ्चः वा अयं भेदः, त्वम् अहम् अयम् इति यो भेदो वर्तते सः परमार्थतः नास्त्येव। तस्मात् उपदेशस्य पारमार्थिकं फलं नास्ति इत्येतदस्माकम् इष्टम् इति प्रथमस्य पक्षस्य समाधानम्। उत्तरार्धेन द्वितीयः पक्षः समाधीयते। स्वरूपावबोधो विकल्पासहिष्णुः इति। द्वितीयः पक्षः कः? द्वितीयः पक्षः प्रतीतितोपि फलाभावः वा इति चेत् प्रतीतितः फलाभावः इति पूर्वपक्षिणा वक्तुं न शक्यते। कुतः? प्रतीतितः फलम् अस्ति इत्येतत् ज्ञानिनाम् अनुभवसिद्धम्। तस्मात् तत्र विकल्पस्य अवसरो नास्ति इत्यभिप्रायः। अग्रे पश्यामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम।